अस्माकं ग्रामं प्रति बहुविधजनाः आगताः भिन्नभिन्नदूरदर्शनं भिन्नभिन्नजनाः आगताः अद्य एकः नूतनः एकदन्ता चानल् तः अपि आगताः तेषामहं स्वागतं करोमि मम महान् सन्तोषः अभवत् ते एकदन्ता चानल् द्वारा संस्कृतं शिक्षणं यच्छन्तः सन्ति समग्रे भारते एतस्य आवश्यकता अस्ति इदानीमेव 2000-अधिकजनाः संस्कृतं पठन्तः सन्ति इतोपि सर्वे जनाः एतस्य उपयोगं कुर्वन्तु लाभं स्वीकुर्वन्तु चानल् कृते सहायं करोतु सब्स्क्राइब् करोतु लैक् करोतु अन्येषामपि वदतु एतेषां शुभं भवतु इति अहं वक्तुम् इच्छामि।